ॐ ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गदिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवसचिवाय च जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेतिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लिङ्घितमहाब्धये बलिनामघ्रकन्याय नमो नः पाहि मारुते। लाभतोऽसि त्वमेवासु हनुमान् राक्षसान्तकः यशो जयं च मे देहि शत्रून्नाशय नाशय स्वाश्रितानामभयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। इति श्रीवासुदेवान्तसरस्वतीकृतं मन्त्रात्मकं श्रीमारुतिस्तोत्रं सम्पूर्णम्। महाशक्तिशाली इस हनुमान मंत्र को सिर्फ आप ही सुने क्या, इतना काफी है। आपको जो भी लोग जानते हैं सबके साथ इसे शेयर करें, इस वीडियो को लाइक करें। फिर एक वीडियो में मिलते हैं। जय जय शंकर, हर हर शंकर।